जनकस्य सुतां देवीं भूमिजातां मनोरमां रामपत्नी नमस्यामि सीतां कमललोचना महालक्ष्मी स्वरूपां तां विष्णोर्वक्षस्थलस्थितां वन्दे विदेहराजस्य तनयां मङ्गलप्रदां शरत्चन्द्रनिभास्यां तां सर्वालङ्कारशोभितां दयासागरसम्भूतां ध्यायामि जनकात्मजाम् पातिव्रत्यतपोनिष्ठा वन्दे तस्याः पदाम्बुजम् अशोकवनमध्यस्था राक्षसी भीभुः परिवृता रामनामजपासक्ता पातु मां शोकनाशिनी हनुमद्दत्तसन्देशा चूडामणि प्रदायिनी भक्तानुग्रहकामिन्यै सीतायै मङ्गलं सदा अग्निमध्ये प्रविष्टाया शुद्धस्वर्णसमप्रभा लोकशिक्षणहेतवे सीतां तां प्रणमाम्यहम् अयोध्यानगरे रम्ये रामवामाङ्कसंस्थिता राज्यलक्ष्मी स्वरूपां तां भजे सर्वार्थसिद्धये न कश्चिन्नापराधेति ब्रुवणा करुणामयी क्षमास्वरूपिणीं देवीं सीतां वन्दे निरन्तरम् सीताराम इति प्रोक्तं तारकब्रह्मनामकं यस्याः नाम प्रभावेण जीवाकृति प्रजायते त्वमेव माता सर्वाणां त्वमेव जगदीश्वरी शरणं त्वां प्रपद्येऽहं रक्ष रक्ष कृपानिधे इदं स्तोत्रं महापुण्यं सीतारामानुजकृतं यः पठेत् भक्तिमान् नित्यं सर्वसम्पत्समन्वितः इति श्री सीता महालक्ष्मी स्तोत्रम् जनकस्य सुतां देवीं भूमिजातां मनोरमां रामपत्नी नमस्यामि सीतां कमललोचना महालक्ष्मी स्वरूपां तां विष्णोर्वक्षस्थलस्थितां वन्दे विदेहराजस्य तनयां मङ्गलप्रदां शरत्चन्द्रनिभास्यां तां सर्वालङ्कारशोभितां दयासागरसम्भूतां ध्यायामि जनकात्मजाम् अनन्यराघवेणासौ भास्करेण प्रभायधा पातु मां सर्वदा देवी विष्णोर्लोकैकमातृका दण्डकारण्यवासेया रामस्यानुगता सती पातिव्रत्यतपोनिष्ठा वन्दे तस्याः पदाम्बुजम् अशोकवनमध्यस्था राक्षसी भीभुः परिवृता रामनामजपासक्ता पातु मां शोकनाशिनी हनुमद्दत्तसन्देशा चूडामणि प्रदायिनी भक्तानुग्रहकामिन्यै सीतायै मङ्गलं सदा अग्निमध्ये प्रविष्टाया शुद्धस्वर्णसमप्रभा लोकशिक्षणहेतवे सीतां तां प्रणमाम्यहम् अयोध्यानगरे रम्ये रामवामाङ्कसंस्थिता राज्यलक्ष्मी स्वरूपां तां भजे सर्वार्थसिद्धये न कश्चिन्नापराधेति ब्रुवणा करुणामयी क्षमास्वरूपिणीं देवीं सीतां वन्दे निरन्तरम् सीताराम इति प्रोक्तं तारकब्रह्मनामकम्
स्थितः इति श्री सीता महालक्ष्मी स्तोत्रम्। అన్ని దాకా పోస్తాను వస్తావు ఇట్లా అన్న అక్కడి నుంచి నడుచుకుంటారా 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 నడుచుకుంటా పో तीसरा क्या इसके अंदर पता है इसको धनुषा बोलते हैं प्रणाम कर लीजिए లోపల रामुलु सीता है रामुलु सीता रामुलु सीता है चारों तरफ लगाना शुरू करते हैं एक तरफ फिर दूसरी तरफ यही चीज बाद में से मजबूत होती है जिसकी वजह से बनने वाली चीज आसान जनकस्य सुतां देवीं भूमिजातां मनोरमां रामपत्नी नमस्यामि सीतां कमललोचना महालक्ष्मी स्वरूपां तां विष्णोर्वक्षस्थलस्थितां वन्दे विदेहराजस्य तनयां मङ्गलप्रदाम्।